श्रीगणेश हन्मात् श्रीचन्द्रकवचस्तोत्रम् अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषि अनुष्टुप्छन्दः श्रीचन्द्रो देवता चन्द्रप्रत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयुरुमुकुटज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनं कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषिचन्द्रमा पातु श्रुतिपातु निशापतिः प्राणं चपाकर पातु, पातु मूकं कुमुदबान्धवः पाँ कंठम च मे स्वास्क जय वर्तृकता करो सुधाक पात वक्षतों निशाक हृदय मे चंद्रो नाभ शंकर भूषण मद्यम पाँ सूरश्रेष्ठ कटीं पा सुधाकुत्तापति पात सदा अब पा मे जंगे पात पादों विभूषद सर्वण्या चांगा पात चंदील वपु एत कवचम दिव्य भुक्ति मुक्ति प्रदायक ये पटेचृनुयादवी भवित्तीीचंद्रकवच